श्री भद्रकाली स्तुतिः। ब्रह्म विष्णु ऊचतुः। नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषं वाक्यं देवा भूमिरेषा नितम्बं पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जं सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद। ब्रह्म विष्णु ऊचतुः। नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषं वाक्यं देवा भूमिरेषा नितम्बं पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जं सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः
श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद। विष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषं वाक्यं देवा भूमिरेषा नितम्बं पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जं सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद। विष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषं वाक्यं देवा भूमिरेषा नितम्बं
पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जम् सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद ब्रह्मविष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषं वाक्यं देवा भूमिरेषा नितम्बं पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जम् सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद ब्रह्मविष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं
द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषम् वाक्यं देवा भूमिरेषा नितम्बम् पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जम् सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद विष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुम् द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषम् वाक्यं देवा भूमिरेषा नितम्बम् पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जम् सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद विष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था
मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषम् वाक्यं देवा भूमिरेषा नितम्बम् पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जं सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद विष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषम् वाक्यं देवा भूमिरेषा नितम्बम् पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जं सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद विष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था
मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषं वाक्यं देवा भूमिरेषा नितम्बं पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जं सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद ब्रह्मविष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषं वाक्यं देवा भूमिरेषा नितम्बं पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जं सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद ब्रह्मविष्णु ऊचतुः नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां
ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्था मीडे कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्था मीडे कालीं विश्वसंहारकर्त्रीं नो ते रूपं वेत्ति शीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुं द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंषि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषं वाक्यं देवा भूमिरेषा नितम्बं पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जं सन्ध्ये द्वेते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्वाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवी विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद।